गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। यदा न लभते हेतु यदा न लभते हेतून् उत्तमाधम मध्यमान् तदा न जायते चित्तं हेत्वभावे फलं कुतः। हम्म, यदा न लभते हेतून् उत्तमाधम मध्यमान् उत्तमाधम मध्यमान् हेतून् यदा न लभते तदा चित्तं न जायते कुतः हेत्वभावे फलं कथं जायते इति। इदानीं तस्य विवरणं पश्यताम्। आ, जा जात्याश्रमविहिताः आशीर्वर्जितैः अनुष्ठीयमानाः धर्माः देवत्वादिप्राप्तिहेतवः उत्तमाः केवलाश्च। तत्र उत्तमाधममध्यमान् हेतून् न लभते यदा न लभते इत्युक्तं खलु। तत्र उत्तमाधममध्यमाः हेतवः इत्युक्तौ के इत्युक्तौ तत्र हेतुशब्देन कर्म गृहीतं। कर्मसु उत्तमकर्म मध्यमकर्म एवं अधमकर्म इति त्रेधा विभागः वर्तते। तत्र उत्तमकर्म इत्यत्रापि द्वैविध्यमस्ति। किं तत् इत्युक्तौ यत् देवत्वादिशरीरप्रापकं कर्म तद् उत्तमकर्म। नाम ज्योतिष्टोमादिकं कृत्वा स्वर्गादिकं गच्छति खलु, तदा देवशरीरं प्राप्नोति, तदपि उत्तमकर्म। किञ्च आशीर्वर्जितैः अनुष्ठीयमानाः ये आश्रमधर्माः ते केवलाः, नाम उत्तमापेक्षयापि उत्कृष्टाः केवलाः। आशीर्वर्जितैः इत्युक्तौ निरभिसन्धि फलाकाङ्क्षां विना, भगवद्गीतायाम् उक्तं खलु अनाश्रितः कर्मफलम् इति। एवञ्च अनाश्रितः कर्मफलं यः कार्यं कर्म करोति तदीयं कर्म केवलं कर्म तद् उत्कृष्टकर्मापेक्षयापि उत्कृष्टमस्ति। सम्यक्। तदेव जात्याश्रमविहिताः आश्रमकर्माणि सन्ति खलु। नाम तत्तद् वर्णाश्रमधर्मत्वेन प्राप्तानां कर्माणाम् आशीर्वर्जितैः अनुष्ठीयमानानां धर्माणां देवत्वादि प्राप्तिहेतूनाञ्च उत्तमत्वं केवलत्वं च वर्तते इति। तदनन्तरं धर्माधर्म व्यामिश्राः मनुष्यत्वादि प्राप्त्यर्थाः मध्यमाः। इदानीं तत्र भगवद्गीतायां वर्तते व्यामिश्रफलमिति क्वचित् आगच्छति, इदानीं स्मृतौ नास्ति। भवतु अत्र मनुष्यलोके पुण्यापुण्यव्यामिश्रता वर्तते, उभयं मिलित्वा। अत एव अत्र किमुच्यते, धर्माधर्म व्यामिश्राः मनुष्यत्वादिप्राप्त्यर्थाः मध्यमाः। तिर्यगादिप्राप्तिनिमित्ताः अधर्मलक्षणाः प्रवृत्तिविशेषाः अधमाः इति उत्तमाधम मध्यमत्वेन कर्मणां विभागः।
तान् उत्तम मध्यम अधमान् अविद्यापरिपाक कल्पितान् यदा एकमेव अद्वितीयम् आत्मतत्त्वं सर्वकल्पनावर्जितं जानन् न लभते न पश्यति। यथा बालैः दृश्यमानं गगने मलं विवेकी न पश्यति तद्वत् तदा न जायते नोत्पद्यते चित्तम् देवाद्याकारैः उत्तमाध्या उत्तममध्यमफलरूपेण। तत्र किमस्ति इदानीम् एतत् त्रयं वर्तते खलु उत्तमाधममध्यमरूपेण कर्मत्रैविध्यम् उक्तम् एतावत्पर्यन्तम्। एतादृशं त्रिविधमपि कर्म अविद्यापरिपाकजन्यम्। अविद्यापरिपाके सत्येव नाम अविद्यायाः फलोन्मुखतायां सत्यामेव किं भवति अस्य प्रवृत्तिः नाम कर्मणां प्रवृत्तिर्भवति। अतः अविद्यापरिपाककल्पितान् एतान् यदा एकमेवाद्वितीयम् आत्मतत्त्वं सर्वकल्पनावर्जितम् इति जानन् न लभते न पश्यति। नाम एकमेवाद्वितीयम् इति आत्मैक्यज्ञानात् किं भवति अज्ञाननिवृत्तिर्भवति। अज्ञाननिवृत्तौ सत्याम् अज्ञानपरिपाकजन्याः एते न भवन्ति। अतः इति सर्वकल्पनावर्जितं जानन् यदा न लभते उक्तकर्म उक्तान् तदा किं भवति नोत्पद्यते चित्तम् देवाद्याकारैः उत्तमाधम मध्यमरूपफलेन। कर्मफलेन चित्तं न जायते न हि असति फलम् उत्पद्यते बीजाद्यभावः। बीजाद्यभावे इति बीजाद्यभावे इव सस्यादि इति वक्तव्यम्। इव इति स्थापनीयम्। बीजाद्यभावे यथा सस्यादीनाम् उत्पत्तिर्न भवति तथा अज्ञानाभावे कर्मणां स्थितिर्न भवति। कर्मणाम् अभावे चित्तस्यापि उत्पत्तिर्न भवति। यतः चित्तस्य उत्पादकं कर्म एव खलु। तत् कर्म एव नास्ति चेत् कथं चित्तम् उत्पद्यते नैव उत्पद्यते इति अभिप्रायः भवति। अनिमित्तस्य चित्तस्य यानुत्पत्तिः समाद्वया अजातस्यैव सर्वस्य चित्तदृश्यं हि तद्यतः। हेतुभावे चित्तं नोत्पद्यते इति ह्युक्तम्। सत्यं खलु हेतुभावे चित्तं नोत्पद्यते इति पूर्वश्लोके उक्तम्। सा पुनः अनुत्पत्तिः चित्तस्य कीदृशी उच्यते। अनुत्पत्तिर्नाम का नाम अनुत्पत्तिः इति कीदृशी स्थितिः स्यात् चेत् तत्र उच्यते। नाम इदानीम् एवं वक्तव्यम् अनुत्पत्तिः इति न वक्तव्यं नाशः इति वक्तव्यः। हेतुभावे अनुत्पत्तिः इत्युक्तौ प्रतिक्षणं चित्तम् उत्पद्यते वा। प्रतिक्षणं चित्तम् उत्पद्यते चेत् कदाचित् कारणस्य प्रतिबन्धे चित्तं नोत्पद्यते इति वक्तुं शक्यते। किं तथा नास्ति। चित्तं कदाचित् उत्पन्नं पूर्वमेव उत्पन्नस्य नाशः वक्तव्यः न तु अनुत्पत्तिः। अतः अनुत्पत्तेः किञ्चित् विवरणं दीयते अत्र। परमार्थदर्शनेन निरस्तधर्माधर्माख्य उत्पत्तिनिमित्तस्य अनिमित्तस्य चित्तस्य या मोक्षाख्या अनुत्पत्तिः सा सर्वदा सर्वावस्थासु समा निर्विशेषा अद्वया च किमस्ति अस्य अनिमित्तस्य चित्तस्य इति श्लोके वर्तते खलु। चित्तम् अनिमित्तं नाम निमित्तरहितं। निमित्तराहित्यं कथं किं तन्निमित्तम् इति यत्र समासमुख्येनैव अत्र प्रतिपादयन्ति। निरस्तधर्माधर्माख्य उत्पत्तिनिमित्तस्य नाम चित्तोत्पत्तेः निमित्तं किमस्ति धर्माधर्माख्यं। धर्माधर्माख्यं द्वयमेव चित्तोत्पत्तेः निमित्तं। तन्निरस्तम् इदानीं ब्रह्मज्ञानेन अविद्यानिवृत्तौ इदं द्वयमपि निरस्तं। यच्च निरस्तधर्माधर्माख्य उत्पत्तिनिमित्तस्य
अनिमित्तस्य चित्तस्य अनिमित्तस्य इत्यस्य अयम् अभिप्रायः धर्माधर्मौ निवृत्तौ एवं धर्माधर्मयोः निवृत्तौ सत्याम् अनिमित्तता आगता चित्तस्य तादृशचित्तस्य अनुत्पत्तिः नाम मोक्षाख्या अनुत्पत्तिः मोक्षो नाम कः इत्युक्तौ अद्वय ब्रह्मस्वरूपा वाप्तिरेव तदेव पश्यतु या मोक्षाख्या अनुत्पत्तिः सा सर्वदा सर्वावस्थासु समा निर्विशेषा अद्वया च इत्येतादृश अनुत्पत्तिः चित्तस्य भवति अस्माभिः चिन्तितं खलु पूर्वोत्पन्नस्य नाशः वक्तव्यः इति तत्र उच्यते पूर्वमपि अजातस्यैव अनुत्पन्नस्य चित्तस्य सर्वस्य अद्वयस्य इत्यर्थः नाम इदानीं चित्तं पूर्वमपि अनुत्पन्नस्यैव चित्तस्य इदानीम् अद्वयस्थितिरुच्यते सैव अनुत्पत्तिः अतः क्लेशो नास्ति स्वभावतः नाम वास्तवतः पूर्वमपि अनुत्पन्नस्य चित्तस्य इदानीं विशेषरूपेण अनुत्पत्तिः नाम ब्रह्मस्वरूपावाप्तिः इत्युच्यते यस्मात् प्रागपि विज्ञानात् चित्तदृश्यं तद्वयं जन्म च किमस्ति विज्ञानात् प्रागपि नाम परमार्थदर्शनानन्तरं धर्माधर्मयोः निरासः इत्युक्तं खलु तादृश ब्रह्मज्ञानात् प्रागपि ब्रह्मज्ञानोत्पत्तेः प्रागपि इदम् एतद्वयं जन्म इत्युभयं चित्तदृश्यमेव नाम किमस्ति चित्तस्य जन्म एवं तद्वयम् इत्युक्तौ धर्माधर्माख्यं द्वयम् इति वा भवतु अथवा द्वैतप्रपञ्चः इति वा भवतु तत्सर्वमपि चित्तदृश्यत्वादेव तत् अस्माभिः चिन्तितं खलु चित्तदृश्यत्वे मिथ्यात्वम् आगच्छति इति पूर्वम् एतैरेव प्रतिपादितं यथा स्वप्ने चित्तदृश्यं मिथ्या तद्वत् जागृत्कालेपि चित्तदृश्यं मिथ्या इत्युक्तम् एवञ्च उत्पत्तिः एवं द्वयं नाम द्वैतप्रपञ्चः अथवा धर्माधर्माख्यं द्वयम् इति इत्यादिकं सर्वमपि चित्तदृश्यं पूर्वमपि विज्ञानात् प्रागपि चित्तदृश्यत्वात् मिथ्याभूतत्वादेव तत् अनुत्पन्नं मिथ्याभूतं वस्तुतः नोत्पद्यते खलु अतः चित्तदृश्यं तद्वयं जन्म च तस्मात् अजातस्य सर्वस्य सर्वदा चित्तस्य समाद्वयैव अनुत्पत्तिः न पुनः कदाचित् भवति कदाचित् न भवति एतादृश अद्वयस्थितिः चित्तस्य कदाचित् ज्ञानात् प्राग् अस्ति ज्ञानानन्तरं नास्ति इत्यादिकं वक्तुं न शक्यते अथवा ज्ञानानन्तरम् अद्वयस्थितिरागता ज्ञानात् पूर्वम् अद्वयस्थितिः चित्तस्य नास्ति इत्यादिकं वक्तुं न शक्यते सदा सर्वेषु कालेषु तस्य अद्वयस्थितिरस्ति एव किन्तु तदनन्तरम् अस्माभिः ज्ञायते केवलं तावदेव विज्ञाने सति अस्माभिः ज्ञातुं शक्यते ततः पूर्वं ज्ञातुं न शक्यते इत्येव विशेषः सर्वदा एकरूपैव इत्यर्थः अनन्तरं किमस्ति बुद्ध्वा निमित्ततां सत्यां हेतुं पृथक् अनाप्नुवन् वीतशोकं तथा कामम् अभयं पदमश्नुते यथोक्तेन न्यायेन जन्मनिमित्तस्य द्वयस्य अभावात् अनिमित्तताञ्च सत्यां परमार्थरूपां बुद्ध्वा हेतुं धर्मादिकारणं देवादियोनिप्राप्तये पृथक् अनाप्नुवन् अनुपादानः त्यक्तबाह्यैषणः सन् कामशोकादिवर्जितम् अविद्यादिरहितम् अभयं पदम् अश्नुते पुनर्न जायते इत्यर्थः अत्र फलमुच्यते उक्तविचारस्य फलम् इदानीम् उक्तन्यायेन किं जातं कस्यापि जन्मनिमित्तं नास्ति यथा उक्तन्यायेन जन्मनिमित्तस्य द्वयस्य अभावात् नाम चित्तस्य जन्मनिमित्तं द्वयं धर्माधर्माख्यं द्वयं चित्तस्य
जन्मनिमित्तम् इत्युक्तं खलु। तस्य अभावात् अनुमित्ततां सत्यां परमार्थरूपां बुद्ध्वा नाम चित्तस्य अनिमित्ततां सत्यां परमार्थरूपां ज्ञात्वा हेतुं धर्मादिकारणं देवादियोनिप्राप्तये पृथक् पृथक् अनाप्नुवन्। नाम चित्तस्य अजन्म मात्रं गृह्णाति चेत् उपयोगो नास्ति। देवादियोनिप्राप्त्यर्थं यदुत्तमं कर्म तदारभ्य मध्यमम् अधमं यत्किमपि कर्म नैव कर्तव्यम्। नाम तत्र इच्छा न स्यात् मया इदं कृत्वा इदं फलं प्राप्तव्यम् इति इच्छा न स्यात्, तथा तथा भवेदिति। अतएव किमस्ति, धर्माधिकारणं देवादियोनिप्राप्तये पृथक् अनाप्नुवन् त्यक्तबाह्यैषणः अनुपादानः त्यक्तबाह्यैषणः बाह्येषणात्यागः कर्तव्यः इत्येव तात्पर्यं तस्य। तथा त्यक्तबाह्येषणः सन् कामशोकादिवर्जितं अविद्यादिरहितं अभयं पदम् अश्नुते पुनर्न जायते इत्यर्थः। एवं वीतशोकः तथा सति किं भवति, वीतशोकं तथा कामम् अभयं पदम् अश्नुते, अभयपदप्राप्तिर्भवति एतादृशस्य। किमस्ति, अभूताभिनिवेशाद्धि सदृशे तत् प्रवर्तते। अभूताभिनिवेशाद्धि सदृशे तत् प्रवर्तते वस्त्वभावञ्च स बुद्ध्वैव निस्सङ्गं विनिवर्तते इति। अभूताभिनिवेशाद्धि सदृशे तत् प्रवर्तते। इदानीं पूर्वम् उक्तं खलु अभूते अभिनिवेशः। वस्तुतः अभूतम् अजातं द्वैतं, वस्तुतः अजाते द्वैते अस्य अभिनिवेशः, इदं सर्वं जातम् इदं सर्वम् अस्ति इति यस्य आग्रहः सः अभूताभिनिवेशः इति। यस्मात् अभूताभिनिवेशात् असति द्वये अद्वयास्तित्व निश्चयः अभूताभिनिवेशः, तस्मात् अविद्या व्यामोह रूपाद्धि सदृशे तदनुरूपे तच्चित्तं प्रवर्तते। इदानीं किमस्ति, अभूताभिनिवेशः इति वर्तते। नाम अभूतं वस्तुतः यद् अभूतम् अस्ति द्वैतं तद् वस्तुतः वर्तते इति यदि ज्ञानं, सत्यता बुद्धिः द्वैतप्रपञ्चे यदि वर्तते, सत्यताग्रहः, तर्हि किं भवति, द्वये तस्मिन् अस्तित्वनिश्चयः अद्वयास्तित्वनिश्चयः इति वर्तते। अद्वयास्तित्वनिश्चयो नाम अद्वैत्वम् अत्र श्रेष्ठत्वाभिप्रायेण, नाम इदम् उत्तमम्, अद्वितीयं नाम इदम् उत्तमं सत्यं, नाम अयं प्रपञ्चः अद्वितीयः सत्यः, अद्वितीयत्वं नाम अत्र श्रेष्ठत्वम् इत्येव अभिप्रायः भवतु। अयं प्रपञ्चः श्रेष्ठः उत्तमः सत्यः इति बुद्धिः जायते अभूताभिनिवेशात्। तादृश अभूताभिनिवेशात् अविद्या व्यामोह रूपात् एतादृश उक्त अभूताभिनिवेशः एव अविद्या व्यामोहः, तादृशात् अविद्या व्यामोह रूपात् चित्तं तदनुरूपे प्रवर्तते। अविद्या व्यामोहवशात् खलु चित्तं प्रवर्तते, अतः प्रवृत्तिरपि अविद्यानुरूपे एव प्रवर्तते, नाम आविद्यकविषयेष्वेव चित्तं प्रवर्तते। तस्य द्वयस्य वस्तुनः अभावं यदा बुद्धवान् तदा तस्मान् निस्सङ्गं निरपेक्षं सद्विनिवर्तते। अभूताभिनिवेशया निवेशात् भवतु। इदानीं किमस्ति, एवञ्च अभूताभिनिवेशात् खलु एवं सञ्जातम्, अतः तस्य द्वयस्य वस्तुनः अभावं यदा जानाति, नाम अभूतं वस्तु अभूतत्वेन यदा ज्ञातुं प्रभवति सः, एतावत्पर्यन्तम् अभूते भूतत्वनिवेशः वर्तते, भूतत्वाभिनिवेशः तथा नास्ति, अभूते अभूतत्व अभिनिवेशः अपेक्षते, अजातम् अजातम् इत्येव ग्राह्यम्।
तथा सति किं भवति? तस्मात् निस्सङ्गं निरपेक्षं सत् विनिवर्तते अभूताभिनिवेशात् इति। हम्म। अभूताभिनिवेशात् सदृशे प्रवर्तते वस्त्वभावं स बुद्ध्वैव निस्सङ्गं विनिवर्तते। निस्सङ्गं सत् सर्वमपि विनिवर्तते, गच्छति, नश्यति। हम्म। भवतु अवगतमित्येव मन्ये, अग्रे गच्छामि। किमपि अवगतम्। नास्ति। अभूताभिनिवेशे सति द्वैतं। यदा अभूताभिनिवेशः अपगच्छति, नाम द्वैताभावं यदा पश्यति, तदा किमपि न तिष्ठति, सर्वं निर्गच्छति, निस्सङ्गः सः अवतिष्ठते इत्येव अभिप्रायः। भवतु। निवृत्तस्य द्वैतविषय तत्र किमस्ति? निवृत्तस्य प्रवृत्तस्य निश्चला हि तदा स्थितिः विषयस्य हि बुद्धानां तत्साम्यम् अजमद्वयम्। निवृत्तस्य द्वैतविषयाद् विषयान्तरे च अप्रवृत्तस्य अभावदर्शनेन चित्तस्य निश्चला चलनवर्जिता ब्रह्मस्वरूप इव तदा स्थितिः या एषा ब्रह्मस्वरूपा स्थितिः चित्तस्य अद्वय विज्ञानैकरसघनलक्षणा। इदानीं चित्तं किं करोति? द्वैतविषये इतस्ततः अटति खलु। एकस्मात् द्वैतविषयात् द्वैतविषयान्तरं गच्छति, वा न वा? तन्निवृत्तं यस्य, नाम विषयाद् विषयान्तरं न गच्छति, अप्रवृत्तं तिष्ठति, नाम निश्चलं, तदेव अभावदर्शनेन, नाम वस्तुनः अभावदर्शनेन, पूर्वश्लोकोक्तरीत्या वस्तुनः नाम लौकिकपदार्थानाम् अभावदर्शनेन चित्तस्य इतस्ततः अटनं न भवति। नाम तत्र अवकाशः वर्तते चेत् अटति चित्तम्। इदानीं तत्र अटितुं लौकिकाः एव पदार्थाः न सन्ति चेत् कथम् अटति? नैव अटति खलु। तदेव उच्यते अभावदर्शनेन नाम लौकिकपदार्थानाम् अभावदर्शनेन चित्तस्य निश्चला चलनवर्जिता ब्रह्मस्वरूप इव तदा स्थितिः भवति। सही अस्माद् विषयः गोचरः परमार्थदर्शिनां बुद्धानां तस्मात् साम्यं परं निर्विशेषम् अजमद्वयं च इति। एवञ्च निश्चललक्षणा स्थितिः उक्ता खलु। विज्ञानैकरसघनलक्षणा स्थितिः चित्तस्य। एतादृशस्थितिः यस्मात् बुद्धानां परमार्थदर्शिनां गोचरः वर्तते, नाम तेषां मार्गः वर्तते अथवा तेषां दृष्टिपथे वर्तते, अतः तत्साम्यं परं निर्विशेषम् अजमद्वयम् इति। नाम तत् तत्त्वदृष्टिभिः अवलम्ब्यमानत्वात् तदतीव उत्कृष्टम् इति। अतएव खलु स्थितप्रज्ञलक्षणानि उच्यन्ते। नाम स्थितप्रज्ञलक्षणानां कथनं कुतः? स्थितप्रज्ञस्य लक्षणानि इति तेषां भवतु, अस्माकं कुतः उपदेशः? अहं तु न स्थितप्रज्ञः, मह्यं स्थितप्रज्ञलक्षणानाम् उपदेशः कुतः भवेत् इत्युक्तौ तत्रैव भाष्ये प्रतिपादितं, भगवद्गीता भाष्ये, यान्येव स्थितप्रज्ञलक्षणानि सन्ति तानि अन्येषां साधनानि ज्ञानसाधनानि सन्ति। नाम स्थितिं प्राप्तुं साधनानि भवन्ति, तेषां लक्षणानि अस्माकं साधनत्वेन उपयुज्यन्ते, अतः तेषां श्रवणं कर्तव्यम्। एवमेव अत्रापि किमुच्यते यत् परमार्थदर्शिनां दृष्टिपथे वर्तते, तेषां गोचरः वर्तते, तत् अस्माभिः ग्राह्यम् उत्तमत्वेन उत्कृष्टत्वेन। चित्तस्य लौकिकपदार्थाभावदर्शनेन निश्चला स्थितिः या सङ्गृहीता, सा निश्चला स्थितिः चित्तस्य सर्वेषाम् अपेक्षिता इत्यभिप्रायः भवति। अजमनिद्रमस्वप्नं प्रभातं भवति स्वयं
सकृद्विभातो हेवैष धर्मो धातुस्वभावतः। अत्र धातुस्वभावतः इत्युक्तौ वस्तुस्वभावतः तस्य स्वभावः इति। पुनरपि कीदृशश्चासौ बुद्धानां विषयः इत्युच्यते। तेषां बुद्धानां ज्ञानिनां विषयः कथं वर्तते इत्युच्यते। स्वयमेव तत्प्रभातम्। तत् नाम चैतन्यं स्वयमेव प्रभातं स्वयमेव उदितम् इति। न आदित्याद्यपेक्षं स्वयं ज्योतिस्वभावम् इति। नाम तत्र किमस्ति, आदित्यादिकमपेक्ष्य एतेषां सर्वं प्रकाशमयं भवति इति न चिन्तनीयं। स्वतः आत्मरूपत्वात् तेषां रात्रावपि अतीव अन्धकारेपि सर्वं प्रकाशमयं भवति। तस्य ज्ञानिनः तदुच्यते। एवञ्च आदित्यादिज्योत्यपेक्षां विनैव स्वयं ज्योतिस्वभावत्वात् उदितं सर्वदैव उदितं स्वयमेव प्रभातम् इति। अजम् अनिद्रम् अस्वप्नम् इत्यादिकं नाम अजं नाम जातिरहितम्, अनिद्रं नाम निद्रादोषरहितम्, अस्वप्नं नाम स्वप्नादिकल्पनारहितम्, प्रभातं भवति। प्रभातम् इत्यस्य अस्माभिः चिन्तितं स्वयं प्रभातं भवति। सकृद्विभातः तत्र ज्ञानस्य सकृद्विभातत्वं किञ्चित् लक्षणत्वेन उच्यते। यतः पश्यतु तत्र ज्ञानं नाम आत्मस्वरूपभूतं ज्ञानं असत्यम्। आत्मस्वरूपभूतस्य ज्ञानस्य ज्ञानान्तरेण प्रकाशः अपेक्षते वा? नास्ति खलु। दीपस्य दीपान्तरेण प्रकाशः नापेक्षते। किन्तु ब्रह्मज्ञाने स्वरूपज्ञाने अज्ञानम् आवृतं वर्तते। यावत्पर्यन्तं तत् आवरणं न भज्यते तावत्पर्यन्तम् अज्ञानं प्रकाशमानमपि जीवस्य न दृश्यते खलु। अतः ब्रह्मज्ञानगत आवरणनिवृत्तिरपेक्षते। तादृश आवरणनिवृत्त्यर्थं ब्रह्मज्ञानं चित्तवृत्तिविषयः भवति। एकदैव ब्रह्मज्ञानं चित्तवृत्तिविषयः भवति। यदा चित्तवृत्तिविषयः भवति ब्रह्मज्ञानं नाम ब्रह्मस्वरूपं, तदा चित्तस्य चित्तस्य न, यदा ब्रह्मज्ञानं विषयताम् आप्नोति तदा तद्गतम् अज्ञानं निवर्तते। अज्ञाननिवृत्तौ स्वयमेव भाति। एवञ्च स्वयं प्रकाश नाम आवरणाभिभव सिद्ध्यर्थम्, आवरणाभिभवद्वारा स्वयं प्रकाश प्राप्त्यर्थं तत्र वृत्तिविषयत्वम् अपेक्षते। अतः सकृदेव वृत्तिविषयत्वम् अस्ति इति कृत्वा सकृद्विभातं सकृत् ज्ञातं ज्ञानविषयो भवति। लौकिकज्ञानविषयः सकृदेव भवति इति तस्य विशेषणम् अवगतं। सकृद्विभातं नाम एकदैव ज्ञातं। कदा? अखण्डाकार ब्रह्मवृत्तौ एकदैव ज्ञातं ज्ञानविषयत्वम् आपन्नं भवति। सकृद्विभातः सदैव विभातः इत्येतत् एवमपि वक्तुं शक्यते। सकृद्विभातम् इत्युक्तौ एकदैव विभातं एकदैव तस्य प्रकाशः इत्युक्तौ कदाचित् प्रकाशस्य आफ् न भवति, तदापि एकदैव प्रकाशः इति वक्तुं शक्यते सकृद्विभातम् इति खलु। इदानीं आदिनं किञ्चित् लैट् तथैव चलति चेत् किमुच्यते? सर्वदा नाम एकदा आरोपितं सत् सर्वदैव तत् प्रकाशते इति। एकदा आरोपितं किन्तु सर्वदैव प्रकाशते। किन्तु अत्र आरोपणमपि नास्ति, नाम उत्पत्तिरपि नास्ति। सकृद्विभातमिव सर्वदा प्रकाशमानमेव वर्तते इत्यपि अर्थः वक्तुं शक्यते। तत्र सकृद्विभातमिति केनोपनिषद्व्याख्याने एवं रीत्या उक्तम् मया उक्तं खलु। तद्रीत्या केनोपनिषद्भाष्ये उक्तं, तत्र स एव अर्थः आगतः। सदैव विभातम् एषः एवं लक्षणः आत्माख्यः धर्मः धातुस्वभावतः वस्तुस्वभावतः एवं एतादृशः आत्मा इति सिद्धम्। अग्रे गच्छामि।
सुखमाव्रियते नित्यं दुःखं विव्रियते सदा यस्य कस्य च धर्मस्य ग्रहेण भगवान् असौ। एवम् उच्यमानमपि परमार्थतत्त्वं कस्मात् लौकिकैः न गृह्यते इत्युच्यते। नाम सदा विद्यमानमिदं, सदा प्रकाशमानं, बहुभिः उच्यमानं च, तथापि सर्वैः लौकिकैः आत्मतत्त्वं कुतः न गृह्यते इत्युक्तौ तत्र समाधानम् उच्यते। यस्मात् यस्मात् यस्य कस्यचित् वस्तुनः धर्मस्य ग्रहेण ग्रहणावेशेन मिथ्याभिमा मिथ्याभिमानि विशिष्टतया सुखमाव्रियते, अनायासेन आच्छाद्यते इत्यर्थः। इदम् आत्मतत्त्वम् आच्छादितं भवति। कथम् आच्छादितं भवति? तत्र सुखमाव्रियते इति। सुखं नाम अतीव अतीव अनायासेन, सुखं नाम क्रियाविशेषणं तत्। सुखम् अतीव अनायासेन आच्छाद्यते परमात्मतत्त्वम्। कथं नाम तत्र कारणं किम् इत्युक्तौ द्वैतदर्शनमेव। यस्य कस्यचित् धर्मस्य वस्तुनः द्वैतस्य यदा दर्शनं भवति, तादृशदर्शनमात्रेण, द्वैतदर्शनमात्रेण आत्मतत्त्वस्य आवरणं भवति। नित्यं नित्यम् एवमेव भवति। दुःखं विव्रियते सदा, सदापि विवरणम् अतीव दुःखकरं, दुःखसाध्यं। नाम आवरणं तु सुखसाध्यं, सुखेनैव भवति। विवरणं, तस्य उद्घाटनं तु दुःखसाध्यं। तदेव अत्र उच्यते। धर्म मिथ्याभिमान निविष्टतया सुखम् आव्रियते अनायासेन आच्छाद्यते इत्यर्थः। द्वयोपलम्भ निमित्तं हि तत्र आवरणं न यत्नान्तरम् अपेक्षते। तत्र द्वितीयोपलम्भन मात्रेणैव तत्र आवरणमस्ति इति कृत्वा तत्र प्रयत्नान्तरापेक्षा नास्ति इति कृत्वा तत्र अनायासः कीर्तितः। अनायासेनैव आवरणम् इति उक्तं भवतु। दुःखञ्च विव्रियते प्रकटीक्रियते, तस्य प्रकटनं तु दुःखेन भवति, अतीव दुःखकरं भवति। परमार्थज्ञानस्य दुर्लभत्वात् भगवान् भगवानसौ आत्मा अद्वयः देवः इत्यर्थः। तत्र एवम् अन्वयः वक्तव्यः। असौ भगवान् यस्य कस्य च धर्मस्य ग्रहेण सुखमाव्रियते नित्यं, दुःखं विव्रियते सदा इति इत्यन्वयः। अतः वेदान्तैः आचार्यैश्च बहुशः उच्यमानोऽपि नैव ज्ञातुं शक्यः इत्यर्थः। एवं द्वैतदर्शनमात्रेण आवृतं भवति, पुनः उद्घाटने अतीव क्लेशः वर्तते इति कृत्वा अत्र किमस्ति, टिकेट् स्वीकृतं। किमस्ति, भगवानसौ आत्मा अद्वयः देवः सदा आवृतो भवति। आवृतत्वादेव वेदान्तैः आचार्यैश्च बहुशः उच्यमानोऽपि नैव ज्ञातुं शक्यः। अवगतम्? आचार्यो वक्ता कुशलोस्य लब्धा, आश्चर्यो वक्ता कुशलोस्य लब्धा, आश्चर्यो ज्ञाता कुशलानुशिष्टः इति। अत्र किमस्ति, अस्य वक्ता कुशलः लब्धुम् अतीव आश्चर्यकरं वर्तते। नाम अत्र एवं स्थितिर्वर्तते, कठोपनिषद्युक्तम् अस्य आत्मतत्त्वस्य अतीव कौशल्येन वक्ता, नाम निपुणः, वक्तुं निपुणः दुर्लभः वर्तते। भवतु तादृशः गुरुः लब्धश्चेदपि श्रोतुम् आगच्छति खलु, श्रोतुम् आगतोपि अत्यन्तं नैपुण्येन, नाम सम्यक् अवगन्तुं प्रभवति वा इत्युक्तौ तदपि न शक्यते। तत्रापि अत्र इदं वर्तते, क्लेशः वर्तते। आश्चर्यवत् सहस्रं जनाः सन्ति चेत् तत्र एकः अवगम्यते इत्यभिप्रायः। अवगतं खलु, अयं विषयः अवगतः खलु? आचार्य। अस्ति अस्ति नास्ति इति नास्ति इति, अस्ति अस्ति नास्त्यस्ति नास्ति इति, नास्ति नास्ति इति वा पुनः
चलस्थिरोभयाभावैः आवृणोत्येव बालिशः। अत्र चतस्रः कल्पाः उक्ताः, सम्यक् पश्यतु। आ, आ, हम्म, अस्ति, नास्ति, अस्ति नास्ति, नास्ति नास्ति। अवगतम्? अस्ति इत्येकः प्रकारः, नास्ति इत्यपरः प्रकारः, अस्ति नास्ति इत्यपरः प्रकारः, नास्ति नास्ति इति अपरः चतुर्थः इति चत्वारः प्रकाराः। नाम वादिनां प्रकाराः एते। एतेषां नाम पूर्वम् उक्तं खलु, नाम द्वैतदर्शनेन आवरणं भवति इति। इदानीं वादिकल्पितानाम् एतेषां दर्शनेनापि किं भवति? एतेषाम् अवलम्बेनापि आवरणमेव भवति। अतः एतादृश वादिकल्पितचतुष्कोटिनिरासेन आत्मदर्शनं कर्तव्यं, तदा विनिर्मुक्तो भवति इति वक्तव्यं। तदर्थमेव आरम्भः क्रियते। अस्ति नास्ति नास्ति अस्ति नास्ति इत्यादि सूक्ष्मविषया अपि पण्डितानां ग्रहाः भवत तत्र पश्यतु, अस्ति नास्ति इत्यादि सूक्ष्मविषयाः अपि पण्डितानां ग्रहाः भगवतः परमात्मनः आवरणाः एव किमुत मूढजनानां बुद्धिलक्षण इत्येवमर्थं प्रदर्शयन्नाः। नाम किमस्ति? पूर्वस्मिन् नाम पूर्वश्लोके इदमुक्तम्। सर्वेषां नाम सर्वैः बहुभिः बहुधा उच्यते खलु, नाम सद्गुरुभिः बहुभिः नाम एतावत्पर्यन्तं महान्तः बहवः आगताः। सर्वे महान्ताः बहुधा बहुप्रकारेण आत्मतत्त्वं बोधितवन्तः। बोधितश्चेदपि परमात्मा कुतः न गृह्यते सर्वैः इत्युक्तौ द्वैतदर्शनेन आवृतत्वात् इत्युक्तम्। तत्र उच्यते, द्वैतदर्शनमात्रेण परमात्मनः आवरणं सम्भवति वा? यस्य कस्यचित् इदानीं घटः द्रष्टव्यः अथवा शास्त्रोपदेशः कर्तव्यः, नाम शास्त्रविषयः यः कश्चन उपदिश्यते, भवतु अयं शृण्वन् भवति, मध्ये इतस्ततः पश्यति, इतस्ततः विषयदर्शनमात्रेण उक्तार्थस्य ग्रहणं न भवति इति सम्भवति वा? नाम वस्त्वन्तरदर्शनमात्रेण परमात्मदर्शनाभावः, नाम परमात्मनः आवरणं कथं स्यात्? इतरशास्त्रेषु इदानीं वैद्यशास्त्रं कश्चन पठति, मध्ये मध्ये वस्त्वन्तरमपि सः पश्यति, मध्ये मध्ये वस्त्वन्तरं, मध्ये मध्ये सिनेमा गच्छति, इतस्ततः अटति, यत्किमपि करोति, तथापि अस्य वैद्यशास्त्रस्य लाभः भवति, नाम सर्वम् अवगन्तुं प्रभवति। तर्हि वेदान्तविषयेपि तथा स्यात् खलु, मध्ये मध्येपि द्वैतदर्शनं भवतु। द्वैतदर्शनमात्रेण कथं परमात्मनः आवरणं चेत् अवश्यम् आवरणं भवति। तत्र वैद्यशास्त्रे अनन्यव्यापारतया श्रवणं नापेक्षितम्, अत्र तु अपेक्षितं, यतः इदम् आवरणम् अनाद्यविद्या कल्पितम्। नाम तत् अत्यन्त दार्ढ्येन वक्तुं निपुणैः पण्डितैः कल्पितानामपि ज्ञानानाम् आवरकत्वम् अस्ति। नाम पण्डितानां बुद्धयः अपि ब्रह्मस्वरूप आवरकाः चेत् अतीव अल्पानां लौकिकानां बुद्धयः परमात्मनः आवरकाः कुतः न भवन्ति? आवरकाः इत्युक्तौ आवरण निमित्तभूताः। पण्डितानां बुद्धयः एव निमित्तभूताः यदि, तर्हि लौकिकानां बुद्धयः आवरणनिमित्तभूताः कुतः न भवन्ति? अवश्यं भवन्त्येव इत्यभिप्रायः। तदभिप्रायेण इदानीं वदति आचार्यः। तत्र पश्यतु, अस्ति आत्मा इति वादी कश्चित् कश्चन वादी अस्ति आत्मा इति प्रतिपद्यते, नाम तथा गृह्णाति, तथा वदति च स्वपुस्तकेषु आत्मा अस्ति इति कश्चन वदति। नास्ति इत्यपरः वैनाशिकः, कश्चन वैनाशिकः नास्ति इति वदति। अस्ति नास्ति इत्यपरः अर्धवैनाशिकः सदसद्वादी दिग्वासाः। दिग्वासाः नाम दिगम्बरः इत्युक्तौ जैनाः। जैनाः किं वदन्ति? अस्ति नास्ति इति वदन्ति। तेषां
षड्भङ्गीनयः इति वा क्वचित् भाष्ये उक्तं। सप्तभङ्गिन्यायः। सप्तभङ्गीनयः सत्यं। तत्र सप्तभङ्गीनयः प्रकीर्तितः खलु। तद्वत् अस्ति नास्ति इति गृह्णाति आत्मानं। अयं दिग्वास एते दिग्वासाः सदसद्वादी। नास्ति नास्ति इति अत्यन्तशून्यवादी। तत्र शून्यमेव तत्त्वमिति चतुर्थः वर्तते खलु। सः बौद्धः, तादृशः बौद्धः वैनाशिकः नाम बौद्धः इति ग्राह्यम्। नास्ति इति अत्यन्तशून्यवादी। तत्र अस्तिभावः चलः। घटाद्यनित्य अनित्यविलक्षणत्वात्। नास्ति भावः स्थिरः सदा विशेषत्वात्। तत्र चत्वारः प्रकाराः प्रतिपादिताः। अस्ति नास्ति, अस्ति नास्ति, नास्ति नास्ति इति। एतेषां चतुर्णां चलस्थिररूपत्वेन पुनः विभागः कृतः। एतेषां चलस्थिररूपेण विभागः कथं भवति इत्युक्तौ, अस्ति इत्येतद् यद्वर्तते तत् चलम् इत्युच्यते। नाम अनित्यविषयेषु भ्रमति इति कृत्वा चलम्। इदानीं घटः अस्ति इत्युच्यते, कालान्तरेण नास्ति घटः इत्युच्यते खलु। एवञ्च भिन्नं भिन्नं विषयं प्राप्नुवन् चलति इति कृत्वा अस्ति इति पक्षः चलपक्षः, नास्ति इति पक्षः अचलपक्षः। कुतः? सदा अविशेषम् एकरूपं वर्तते नास्ति इत्यत्र। अतः अस्ति इति चलं, नास्ति इति अचलम्। नास्ति भावः स्थिरः सदा अविशेषात्। उभयं चलस्थिर विषयत्वात् सदसद्भावः अभावः अत्यन्ताभावः। नाम चलस्थिर उभयाभावैः, नाम चलस्थिरपक्षयोः उभयोरपि अभावैः इत्यर्थः। तत्र पश्यतु, प्रकारचतुष्टयस्यापि तैः एतैः चलस्थिरोभयाभावैः सदसद्वादी सर्वोऽपि भगवन्तम् आवृणोत्येव। नाम इदानीं कश्चन अस्ति इति वदति, कश्चन नास्ति इति वदति, कश्चन अस्ति नास्ति इति, कश्चन नास्ति नास्ति इति। एवम् एते परस्परं किं कुर्वन्ति? परस्पराभावं प्रदर्शयन्ति। नास्ति इति वादी अस्ति इत्यस्य प्रतिषेधं करोति, अस्ति इति वादे नास्ति इत्यस्य प्रतिषेधं करोति इति परस्परं प्रतिषेधात् चलस्थिर उभयाभावः आगतः। एतादृशैः चलस्थिर उभयाभावैः अयं परमात्मा आवृणोत्येव। उभयाभावैः सदसद्वादी सर्वोऽपि भगवन्तम् आवृणोत्येव बालिशः अविवेकी। बालिशः इति वर्तते। बालिशः नाम अविवेकी। अविवेकी अयं द्वैतवादी परमात्मानम् आवृणोति इत्यर्थः। यद्यपि पंडितः बालिशः एव परमार्थतत्त्व अनवबोधात् किमुत स्वभावमूढः जनः इति अभिप्रायः। नाम एते पंडिताः सर्वेपि शास्त्ररचने समर्थाः। नाम एते शास्त्ररचनायां समर्थाः एते पंडिताः अपि यदि परमार्थतत्त्व अनवबोधात् बालिशाः अविवेकिनः इत्येव कथ्यन्ते, तर्हि स्वभावतः मूढः लौकिकः बालिशः न भवति वा? अवश्यं भवति। बालिशत्वादेव सः आत्मानम् आवृणोति। आत्मानम् आवृत्य आत्मतत्त्वं बोधितुमपि ज्ञातुं न प्रभवति इत्यर्थः, इत्यन्वयः आगच्छति। कीदृक् पुनः परमार्थतत्त्वं यद् अवबोधात् बालिशः पंडितः भवति इत्यतः आह। भवतु, परमार्थतत्त्वं कीदृशं वर्तते? कीदृक् पुनः परमार्थतत्त्वं यद् अवबोधात् बालिशोऽपि पंडितो भवति। अत्यन्तम् अविवेकी अपि पंडितः
यं ज्ञात्वा भवति तत् तत्त्वं परमार्थतत्त्वं कीदृशमस्ति इति इदानीं ज्ञापयति बोधयति। पश्यतु। कोट्यश्चतस्र एतास्तु ग्रहैर्यासां सदावृतः भगवान् भगवान् आभिरस्पृष्टः येन दृष्टः स सर्वदृक्। एवञ्च अत्र भगवत्तत्त्वं तदीयं ज्ञानञ्च उभयं प्रतिपाद्यते। तत्र पश्यतु। कोट्यः प्रावादुकशास्त्र निर्णयान्ताः एताः उक्ताः अस्ति नास्ति इत्याद्याः चतस्रः यासां कोटीनां ग्रहणैः उपलब्धि निश्चयैः सर्वदा आवृतः आच्छादितः तेषामेव प्रवादुकानां यः सः भगवान्। तत्र पश्यतु। प्रथमं वाक्यं कोट्यश्चतस्रः एतास्तु ग्रहैः यासां सदावृतः। चतस्रः कोट्यः सन्ति इत्युक्तं खलु। एतैः चतस्रभिः कोटिभिः यासाम् अविवेकिनां परमात्मा सदा आवृतः वर्तते इति एकः भागः। नाम अविवेकिनां तु अयं परमात्मा एतैः चतस्रभिः कोटिभिः आवृतः वर्तते, किन्तु वस्तुतः ताभिः चतस्रभिरपि कोटिभिः अस्पृष्टः अस्ति भगवान्। सम्यक्। अस्पृष्टत्वादेव अस्पृष्टत्वादेव तादृशं शुद्धमात्मानं यः पश्यति सः सर्वदृक् सर्वज्ञः संवृत्तो भवति। अवगतं? नाम वस्तुतः ताभिरस्पृष्टः यः परमात्मा तादृश परमात्मानं यः पश्यति सः सर्वदृक् इत्यभिप्रायः। आच्छादितः तेषां प्रवादुकानां भगवान् आभिः अस्ति इत्यादि कोटिभिः अस्पृष्टः अस्ति अस्त्यादि विकल्पना वर्जितः इत्येतत् येन मुनिना दृष्टः ज्ञातः वेदान्तेषु औपनिषदः पुरुषः स सर्वदृक् सर्वज्ञः परमार्थपण्डितः इत्यर्थः। स एव परमार्थतः पण्डितः, न तु शास्त्रज्ञानवान् पण्डितः, अपि तु एतादृश परमात्मानं यः पश्यति स एव वस्तुतः पण्डितः इति। अनन्तरं किमस्ति? प्राप्य सर्वज्ञतां कृत्स्नां ब्राह्मण्यं पदमद्वयं अनापन्नादिमध्यन्तं किमतः परमीहते। प्राप्यतां यथोक्तां कृत्स्नां समस्तां सर्वज्ञतां ब्राह्मण्यं पदं सः ब्राह्मणः। तत्र किमस्ति? ब्राह्मणः इति शब्दस्य अर्थः कः इत्यत्र अत्र प्रतिपादयन्ति। यथोक्तां कृत्स्नां सर्वज्ञतां यः प्राप्नोति सः ब्राह्मणः। नाम ब्राह्मण्यं ब्रह्मतत्त्वं ब्रह्मज्ञानेन यः ब्रह्मतत्त्वं प्राप्नोति सः ब्राह्मणः इति अत्र व्याख्यानं कृतम्। एषः नित्यः महिमा ब्राह्मणस्य। नाम तत् अत्रापि ब्राह्मणशब्दप्रयोगः ब्रह्मस्वभावे एव प्रयुक्तः श्रुतौ। आदिमध्यान्ताः उत्पत्तिस्थितिलयाः अनापन्नाः अप्राप्ताः यस्य अद्वयस्य पदस्य न विद्यन्ते तदनापन्नादिमध्यान्तं ब्राह्मण्यं पदम्। एतादृशं ब्राह्मण्यं पदम् अनादिमध्यान्तम् आदिमध्यन्तरहितं तादृश अनादिमध्यान्त युक्तं ब्राह्मण्यं पदमिदं तदेव प्राप्य लब्ध्वा किमतः परं आत्मलाभादूर्ध्वम् ईहते चेष्टते निष्प्रयोजनम् इत्यर्थः। तत्र पश्यतु। प्राप्य सर्वज्ञतां कृत्स्नां ब्राह्मण्यं पदमद्वयं
अनापन्नादिमध्यान्तं किमतः परमीहते इति। नाम सर्वज्ञतां यद् ब्रह्मस्वभावः यः वर्तते, ब्रह्मस्वभावं प्राप्तः ब्रह्मज्ञानेन, किञ्च अनापन्नादिमध्यान्तः जातः, तेषाम् आदिमध्यन्तरहितः सः जातः। आ, एतादृशस्थितौ वर्तमानः सः अतः परम् आत्मलाभात् ऊर्ध्वम् अत्यन्त उत्कृष्टलाभात् नाम ब्रह्मलाभः सर्वफलप्राप्तिरूपः इत्युच्यते। तत्र उच्यते खलु यथा नाम न यथा नदीजलं नदीजलं सर्वमपि समुद्रे गच्छति, अतः एकैकनदीस्नानेन यथा पुण्यं भवति, तदपेक्षया शतगुणोत्कृष्टं पुण्यं भवति समुद्रस्नाने इति। भगवद्गीतायामपि एतादृशम् आपूर्यमाणवचन तन्नास्ति, अन्यत् किमपि भवतु, इदानीं स्मृतौ नास्ति, एतादृश एव अर्थः। नाम यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। वेदेषु यावत् फलं कथितं, नाम अस्मादिदं भवति अस्मादिदं भवति इति सर्वं वेदे कथितं, नाम तत् सर्वमपि यत्र यद् ज्ञातं सत् लभ्यते तद् ब्रह्म इति। एवञ्च प्रकृतेऽपि तादृशमेव उच्यते, तादृशं ब्रह्म प्राप्तश्चेत् तादृशं ब्रह्म प्राप्तवान् अयं प्राप्तवान् चेत् अयं इतः परं किम् ईहते, किम् इच्छति, किं प्राप्तुम् इच्छति, इतः परं प्राप्तुं किमपि नावशिष्टं, किमपि नापेक्षितम् इति। इत्येतावत्पर्यं तदेव पश्यतु। प्राप्य सर्वज्ञतां कृत्स्नां ब्राह्मण्यं पदमद्वयम् अनापन्नादिमध्यान्तं किमतः परमीहते, अतः परं किमीहते, किं चेष्टते, निष्प्रयोजनं नैव तस्य कृतेनार्थः, तस्य इच्छा नास्ति, अत एव किञ्चित् कृत्वा फलम् आप्तव्यमपि तस्य किमपि न भवति। नैव तस्य कृतेनार्थः न कृतेनेह कश्चन, कृत्वा वा अकृत्वा वा सः किमपि प्रयोजनं नूतनं नाप्नोति, यतः ब्रह्मैव प्राप्तवान् चेत् तत्र अल्प अल्पफलानाम् अपेक्षैव न भवति इत्यभिप्रायः। भवतु, अत्र स्थापयामः। सद्यः 9:00 जातं खलु, इतोपि 15 श्लोकाः अवशिष्टाः, श्वः पूर्यते, चिन्ता नास्ति।